ॐ नमो भगवते वासुदेवाय। कैंटो 6 चैप्टर 8 श्री नारायण कवचन श्रीमद्भागवत। अत श्रीमद्भागवत पुराणांतर्गत श्रीनारायण कवचम् श्रीराजोवाच। यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवं स्तन्ममाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो अजयन्नुधे। श्रीबादरायणिरुवाच। वृतः पुरोहितस्त्वाष्ट्रो महीन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। श्रीविश्वरूप उवाच। धौतांग्रिपाणिराचम्य सपवित्र उदन्मुखः कृतस्वांगकरन्यासो मंत्राभ्यां वाग्यतः शुचिः। नारायण परं वर्मा सन्नह्येद्भय आगते पादयोर्जानुरोर्वो उदरे हृदयथोरसि। मुखे शिरस्यानुपूर्व्यात् ओंकारादीनि विन्यसेत्। ओं नमो नारायणायेति विपर्ययम् अथापि वा करन्यासं ततः कुर्यात् वादसाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यङ्गुष्ठपर्वसु न्यसेत् हृदय ओङ्कारं विकारमनुमूर्धनि। शकारं तु भ्रुवोर्मध्ये नकारं शिखया न्यसेत्। वेकारं नेत्रयोर्युञ्ज्यान् नकारं सर्वसन्धिषु। मकारमस्त्रमुत्तिश्य मन्त्रमूर्तिर्भवेत्पुतः। सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशे। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिम् इमं मन्त्रम् उदाहरेत्। ॐ नमो नारायणाय। ॐ नमो भगवते वासुदेवाय। ॐ विष्णवे नमः। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान्दधानोष्टगुणोष्टबाहुः। जलेषु मां रक्षतु मत्स्य मूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमः खेयवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहोऽसुरयूथपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेर्दुर्न्यपतंश्च गर्भाः। रक्षत्वसो माध्वनि यज्ञकल्पः
स्वतंश्रयोन्नीतधरोवराः रामो त्रिकूटेश्वध विप्रवासे सलक्ष्मणो व्यात्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्चहासात् दत्तस्त्वयोगाधत योगनाथः पायात् कुनेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् हयशीर्षामां पतितेवहेलनात् देवशिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयात् अशेषात् धन्वन्तरिर्भगवान् पार्थपथ्यात् द्वन्द्वात्भयात् ऋषभो निश्चितात्मा यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाषण्डगणप्रमादात् कल्किः कलेः कालमलात्र पातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मद्यं दिने विष्णुरवीन्द्रपाणिः देवोऽपराह्णे मतुहोग्रथन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिक्मनेमी भ्रमत्समन्तात् भगवत्प्रयुक्तम् दन्दग्धि दन्दग्धि अरिसैन्यमाशु कक्षं यथा वात सखो हुताशः गदेश निस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्डि अजितप्रियासि कुष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारिन् त्वं यातु धानप्रमथप्रेतमातृ पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनो आरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्यम् ईश प्रयुक्तो मम छिन्दि छिन्दि चक्षूंषि चर्मं क्षतचन्द्रच्छादय द्विषामघोनां परपापचक्षुषां येन्नो भयं ग्रहेभ्यो अभूत् केतुभ्यो नुभ्य एव च सरीसृपेभ्यो दंष्टृभ्यो भूतेभ्यो अम्होभ्य एव च सर्वान्येतानि भगवन्नामरूपानुकीर्तनात् प्रयान्तु संक्षयं सत्यो येन श्रेयः प्रतीपका गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नामरूपयानायुधानिनः
बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणा यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः दिदिक्षु दिक्षूर्ध्वमतः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयल्लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः अतः फलश्रुतिः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यसे अञ्जसायेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सत्यः साद्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याध्यादिभ्यश्च कर्यचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनी तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सत्यः स विमानो ह्यवाक्षिराः सवालिखिल्यवचनात् अस्थीनियादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच ययिदं शृणुयात् काली यो धारयति चात्रुतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्याम् अधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे असुरान् इति श्रीमद्भागवतमहापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नाम अष्टमोऽध्यायः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते ॐ तत्सत् श्रीमन्नारायणायेति समर्पयामि हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा हरे रामा राम राम हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे